द्वादशोऽध्यायः ध्यानम् विद्युद्दामसमप्रभाम् मृगपतिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवालखेटविलसद्धस्ताभिरासेविताम् हस्तैश्चक्रगदासिखेटविशिखांश्चापम् गुणम् तर्जनीम् बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे। ॐ देव्युवाच एभिस्तमैश्च माम् नित्यम् स्तोष्यते यः समाहितः तस्याहम् सकलाम् बाधाम् नाशयिष्याम्यसंशयम् मधुकैटभनाशम् च महिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वद्वधम् शुम्भनिशुम्भयोः अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषाम् दुष्कृतम् किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यम् न चैवेष्टवियोजनम् शत्रुतो न भयम् तस्य दस्युतो वा न राजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यम् पठितव्यम् समाहितैः श्रोत्रव्यम् च सदा भक्त्या परम् स्वस्त्ययनम् हि तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातम् माहात्म्यम् शमयेन्मम यत्रैतत्पठ्यते सम्यग् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वम् ममैतच्चरितमुच्चार्यम् श्राव्यमेव च जानता जानता वापि बलिपूजाम् तथा कृताम् प्रतीक्षिष्याम्यहम् प्रीत्या वह्नि होमम् तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् ममैतन्माहात्म्यम् श्रुत्वा भक्तिसमन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यम् तथा चोत्पत्तयः शुभाः पराक्रमम् च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयम् यान्ति कल्याणम् चोपपद्यते नन्दते च कुलम् पुंसाम् माहात्म्यम् मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यम् शृणुयान्मम उपसर्गाश्रमम् यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नम् च नृभिर्दुष्टम् सुस्वप्नमुपजायते बालग्रहाभिभूतानाम् बालानाम् शान्तिकारकम् सङ्घातभेदे च नृणाम् मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणाम् बलहानिकरम् परम् रक्षोभूतपिशाचानाम् पठनादेव नाशनम् सर्वम् ममैतन्माहात्म्यम् मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणाम् भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत्सुचरिते श्रुते श्रुतम् हरति पापानि तथारोग्यम् प्रयच्छति
रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघार्णितो वा वातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वबाधासु घोरासु वेदानाभ्यर्थितोऽपि वा स्मरन्ममैतच्चरितम् नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितम् मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयता तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसिनि तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा बुद्धिं प्रयच्छति व्याप्तं तयैतत्सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्राश्च मतिं धर्मे गतिं शुभाम्।